ശ്രീ ശ്നം ലഘുന്യാസ ॐ नमो भगवते रुद्राय ॐ मदाल् मानगुं श्रीरुद्ररूपं ध्याये शुद्धस्फटिकसङ्गाशं त्रिनेत्रं पञ्चवक्त्रगं गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्गाङ्गं नागयज्ञोपविदिनं व्याघ्रचर्मोत्तरीयं च वरेण्यमभयप्रथं धारिणं शूलपाणिनं ज्वलन्दं पिङ्गलजडा शिखामुद्योदधारिणम् वृषस्कन्दसमारूढम् उमादेहार्धारिणम् अमृतेनाप्लुदं दिव्यसमन्विदं दिग्देवदासमायुक्तं सुरासुरनमस्कृतं नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययम् सर्वव्यापिनमीशम् रुद्रं वैविश्यरूपिणम् एवं ध्यात्वा द्विज सम्यक् तथो यजनमारभेम् अधाधु रुद्रस्नानार्चनाभिषेकविधिं व्याख्यास्यामः आधिद तीर्थे स्नात्वा उदीत्य शुचिः प्रयदो ब्रह्मचारी പ്രതിഷ്ട പാദയോർവിഷ്ണുതിഷു ഹോർഹര ബാഹോരിഡരെ അഗ്നിസ്തിഷ്ട്രൃ ശിവസവ തിഷന്തു वक्त्रे सरस्वतीतिष्ठतु नासिकयोर्वायुत्तिष्ठतु नयनयो चन्द्रादित्यौ तिष्ठेदं कर्णयोरश्विनौ तिष्ठेदं ललाडे रुद्रस्तिष्ठन्तु मूर्धन्यादित्य शिरसि महादेवस्तिष्ठतु शिखायां वामदेवस्तिष्ठतु पृष्ठे पिनागी तिष्ठतु पुरदशूली तिष्ठतु पार्श्वयो शिवा शङ्करौ तिष्ठेदा सर्वतो वायुत्तिष्ठतु ततो बहिः सर्वदोऽग्निर्ज्वालामाला परिवृधतिष्ठतु सर्वेषु अङ्गीषु सर्वा देवदा यदा स्नानं तिष्ठन्तु मागुं रक्षन्तु निर्मी वाजिश्रितः वा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि वायुर्मी प्राणीश्रिदः प्राणो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि सूर्यो सूर्योमि चक्षुषिश्रिदः चक्षुर्हृदये हृदयं मयि अहम् अमृते अमृतं ब्रह्मणि चन्द्रमामि मनसि श्रुतः मनोहृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे श्रुताः हृदये हृदयं मयि अहम् अमृते अमृतम् ब्रह्मणि आ... औषधि वनस्पदयो मे लोमानि लो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि इन्द्रो मे Today I'm. नित्य परमपुरुष स एष रुद्रो देवता नमः शिवाय दि बीजम् शिवतराय दि शक्तिः महादेवायधि कीलकम् श्री साम्ब सदा प्रसाद सिद्ध्यर्थे जमे विनियोगः

अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमास्यात्मने शिरसि स्वाहा चादुर्मास्यात्मने शिखाय वषड निरूढ पशुबन्धात्मने कवचाय हुं ज्योतिष्टोमात्मने नेत्रयाय वौषड् सर्वकृत्वात्मने अस्त्राय भूर्भुवस्सुरो दिक्बंदः ध्यानं आपातालन भस्तलांद भुवन ब्रम्मांडमा भीस्पुरद जोधिस्पाडिकलिंग मौलि विलसत् पूर्नेंदु ध्याये दीप्सितसिद्धै पदम् विप्रोऽभिषिञ्जे शिवम् ब्रह्माण्ड व्याप्त देह वसित हि मरुज भासमाना भुजङ्गैः कण्डे काला कबर्द कलित शशि कला चण्ड कोदण्ड हस्ताः त्रक्षा रुद्राक्षमाला प्रगणित विभव शाम्भवा रुद्रा श्रीरुद्रसूक्त प्रगडिद विभव न प्रयच्छन्तु सौख्यम् ॐ गणानां त्वां गणपति कुं हवामहे कवीं कवीनामुपमस्त्रवस्तमं ज्येष्ठराजम्ब्र यन्दार्ता शिवच मे विश्वं च मे महच्च मे संविच मे ज्ञात्रं च मे लयच्छ मृतं जमे मृदं जमे यक्ष्मं जमेरायच्छीवादुच मेर्